पूर्वं वरदराजपुरं गौतमसेनः नाम राजा पालयति स्म। सः महान् शिवभक्तः आसीत्। सः कोऽपि कलाविद् तस्य आस्थानम् आगत्य स्वस्य कौशलं यदि प्रदर्शयति तर्हि तस्मै यथायोग्यं पुरस्कारं ददाति स्म सः। सौम्यपुरनामके नगरे नागशङ्करः नाम शिल्पी निवसति स्म। उत्तमं देवताविग्रहं निर्माय प्रतिष्ठाप्य अपूर्वैः शिल्पैः युक्तः रमणीयः देवालयः निर्मातव्यः इति तस्य प्रबला इच्छा आसीत्। तदर्थं तेन 1,00,000 सुवर्णनाणकानि अपेक्षयन्ते स्म। एतावत् धनं कुतः प्राप्तव्यम् इति तस्य समस्या आसीत्। नागशङ्करः बहुधा विचिन्त्य अमृतशिलया एकम् अर्धनारीश्वरविग्रहं निर्मितवान्। तं स्वीकृत्य गौतमसेनसमीपं गतवान् च। तत् शिल्पं दृष्ट्वा नितरां सन्तुष्टः राजा एतस्मै 8,100,000 सुवर्णनाणकानि दीयन्ताम् इति आदिष्टवान्। तदा मन्त्री कोषागारात् 8,100,000 सुवर्णनाणकानि आनीय नागशङ्कराय दातुम् उद्युक्तः। वस्तुतः तु नागशङ्करः भावितवान् आसीत् यत् सन्तुष्टः राजा 1,00,000 सुवर्णनाणकानि दद्यात् इति। अतः अल्पस्य धनस्य प्राप्तिसम्भावनां दृष्ट्वा सः किञ्चिदिव असन्तुष्टः। किं करणीयम् इदानीम् इति सः क्षणकालं चिन्तितवान्। तावता कश्चन उपायः स्फुरितः तस्य मनसि। सः महाराजं विनयेन निवेदितवान्। महाप्रभो, भवान् अधिकशब्दम् आधिक्येन प्रयुक्तवान्। अधिकशब्दः एकवारम् एव भवतु, अपरत्र षष्ठी भवतु। षष्ठी खलु कामधेनुः इति उच्यते। अतः मह्यं कृपया 8,100,000 ददातु, तेन अहं सन्तुष्टः भवेयम् इति। शिल्पिनः वाक्चातुर्यं दृष्ट्वा नितरां सन्तुष्टः राजा भवतः चातुर्येण अहं सन्तुष्टोऽस्मि इति शिल्पिनम् उक्त्वा मन्त्रिणम् उद्दिश्य एतस्मै 8,100,000 एव दीयताम् इति आदिष्टवान्। एवं राजातः 1,00,000 सुवर्णनाणकानि प्राप्य उत्कृष्टं देवालयं निर्माय तृप्तिं प्राप्तवान् नागशङ्करः।